जगद्गुरु श्रीमच्छङ्करभगवत्पूज्यपादाचार्याः दक्षिणस्यां दिशि शृङ्गगिरिक्षेत्रे दक्षिणाम्नाय शारदापीठं प्रतिष्ठाप्य स्वशिष्येषु ज्ञानेन वैदुष्येण वयसा च वृद्धान् वार्तिककारान् जगद्गुरु श्रीमत्सुरेश्वराचार्यान् अस्य पीठस्य प्रथमाधिपतित्वेन न्ययुञ्जत। तदनन्तरं जगद्गुरु श्रीमद्विद्यातीर्थ, श्रीमद्विद्यारण्य, श्रीमत्सच्चिदानन्दभारती, श्रीमन्नृसिंहभारती, श्रीमत्सच्चिदानन्दशिवाभिनव नृसिंहभारती, श्रीमच्चन्द्रशेखरभारती, श्रीमदभिनवविद्यातीर्थ महास्वामी प्रभृतिभिः महामहिममण्डितैः जगद्गुरुवरेण्यैः अधिष्ठितं सत् इदं पीठम् अद्यापि अविच्छिन्नया गुरुपरम्परया विराजते। एतत् पीठम् अधितस्थिवांसः सर्वेऽपि जगद्गुरवः सर्वातिशायि महिमसम्पन्नाः, सकलशास्त्रनदीष्णाः, तपोनिधयः, श्रौतस्मार्त सदाचार परिपालन धुरन्धराः,